नमस्सर्वेभ्यः सुस्सायं च। अद्य साहित्ये वृत्तं पठामः। आदौ वसन्ततिलकः। उक्ता वसन्ततिलकातभजा जगौगः यस्य त्वया व्रणविरूपणमिङ्कुदीनां तैलं न्यषिच्यतमुखे कुशसूचिविद्धे श्यामाकमुष्टिपरिवर्धितको जहाति सोऽयं न पुत्रकृतकः पदवीं मृगस्ते। वसन्ततिलकायां तगण भगण जगण जगण गुरुद्वयम् एवं 14 संख्या गण चतुष्टयं 12 वर्णाः पुनः गुरुद्वयं वर्णद्वयं मिलित्वा 14 वर्णात्मिका वसन्ततिलक। मालिनी ननमययुतेयं मालिनी भोगिलोकैः सरसिजमनुविद्धं शैवलेनाभिरम्यं मलिनमभिहिमांशोर्लक्ष्मलक्ष्मीं तनोति इयमधिगमनोज्ञा वल्कलेनाभितन्वी किमिव हि मधुराणां मण्डनं नाकृतीनाम्। अत्र नगन नगन मगन यगण यगण एवं गणपञ्चकं 15 वर्णात्मिका मालिनी। भोगी लोकैः भोगी इत्युक्ते सर्पः 8 संख्या सूचयति। लोकः 7 लोकाः सन्ति। एवं यदा 8 वर्णाः समाप्यन्ते तदानीं स्थगनं करणीयं यतिः भवति। पुनः 7 वर्णानन्तरं पादस्य समाप्तिः भवति, तत्रापि समाप्तिः। अग्रिमपादेपि 8 वर्णपर्यन्तं समाप्तिः, अनन्तरम् अग्रिमः एवं 8 7 मिलित्वा 15 वर्णानि। शिखरिणी रसैरुद्रैश्चिन्ना यमनसफलागः शिखरिणी यगण मगण नगण सगण भगण लघु एकं गुरु। तर्हि 5 गणाः 15 संख्या प्लस् लघु गुरु मिलित्वा 17 वर्णात्मिका शिखरिणी। उदाहरणम् इदं विश्वं पाल्यं विधिवदभियुक्तेन मनसा प्रिया शोको जीवं कुसुममिव धर्मोग्लपयति स्वयं कृत्वा त्यागं विलपनविनोदोऽप्यसुलभः तदद्याप्युच्छ्वासो भवति ननुलाभो हिरुदितम्। मन्दाक्रान्ता जलधिषडगैम्भौ नतौ ताद्गुरु चेत्। तत्र पूर्वं शिखरिणी मध्ये लक्षणायां रसैरुद्रैश्चिन्ना इति अस्ति खलु। तत्र रसैः इत्यत्र 6 रसैः 6 इति संख्या सूचयति। रुद्रैः 11 रुद्राः सन्ति। तर्हि 6 वर्णाः यदा समाप्यन्ते तदानीं यतिः भवति, अनन्तरं 11 वर्णपर्यन्तम्
एवं 6 + 11 17 वर्णाः इत्यर्थः। इदानीं मन्दाक्रान्ता। मन्दाक्रान्ता जलधिषडगैं भौनतौ तात् गुरु चेत्। अर्थात मगण भगण नगण तगण तगण गुरुद्वय गुरु गुरु अत्रापि 15 + 2 आगलय्य 17 वर्णात्मिका मन्दाक्रान्ता। तत्र यदि कथं भवति? जलधि जलधि नाम 4 सन्ति, 6 षडेव, 4 + 6 10। अनन्तरम् अगै अगै इत्युक्ते पर्वत, तद् 7 भवति, 7 पर्वताः सन्ति। एवं 10 + 7 17। तर्हि चतुर्वर्णपर्यन्तम् एक यदि भवति, अनन्तरं षड्वर्णपर्यन्तम्, अनन्तरं सप्तवर्णपर्यन्तम्। उदाहरणं कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमत्तः शापेनास्तङ्गमितमहिमा वर्षभोग्येन भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगीर्त्याश्रमेषु। अत्र कश्चित् कान्ता वर्णचतुष्टयं यदि, विरहगुरुणा षड्वर्णाः यदि, स्वाधिकारात् प्रमत्तः सप्तवर्णः। एवं गच्छति। शार्दूलविक्रीडितम्। सूर्याश्वेर्मसजास्तथा स गुरवः शार्दूलविक्रीडितम्। अत्र सूर्य 12 आदित्याः सन्ति इत्यतः सूर्यशब्दः। तर्हि 12 वर्णपर्यन्तं यदि भवति, अनन्तरम् अश्वैः 7 अश्वैः सन्ति, 7 अश्वाः सन्ति। एवं 12 + 7 19 वर्णात्मिका शार्दूलविक्रीडिता। शिखरिणी मन्दाक्रान्ता च 17, मालिनी 15, वसन्ततिलका 14। इदानीं शार्दूलविक्रीडितस्य उदाहरणं पश्यामः। आवासो विपिनायते प्रियसखी मालापि जालायते तापोऽपि श्वसितेन दावदहन ज्वालाकलापायते सापि त्वद्विरहेण हन्दहरिणी रूपायते हा कथं कन्दर्पोऽपि यमायते विरजयन् शार्दूलविक्रीडितम्। अनन्तरं स्रग्धरा। मृभ्नैर्यानां त्रयेण त्रिमुनियतियुता स्रग्धरा कीर्तितेयम्। अर्थात मगण रेफ भगण नगण यगण यगण यगण। एवं सप्तगणाः 7 गुण 3 कथं भवति? 21 वर्णात्मिका स्रग्धरा। यदि कुत्र भवति? 7 7 7 प्रथमसप्तवर्णपर्यन्तं यदि भवति, अग्रिमसप्तवर्णपर्यन्तं यदि भवति, अग्रिमसप्तवर्णपर्यन्तं यदि भवति। उदाहरणं या सृष्टिस्रष्टा
दृष्टुराद्या वहति विधिहुतं याहविर्या च होत्री ये द्वे कालं विधत्तः श्रुतिविषयगुणा या स्थिता वाप्य विश्वम् यामाहुः सर्वभूतप्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु वस्त्वाभिरष्टाभिरीशः। एवं वृत्तपठनं समाप्तं। धन्यवादः।